सदा बालरूपापि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रापि पञ्चास्यमाना विधीन्द्रादिमृग्य गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदि द्योतते मे मुखान् निस्सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारि देहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गता मानवा मे भवाम्बोधिभारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यगास्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाब्धेस्तरङ्गालयं यान्ति तुङ्गा तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्गीर्णां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम्। गिरौ मन्निवासेन रायेऽधिरूढा तदा पर्वते राजतेऽधिरूढा इति बभ्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्बोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोभसञ्चन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्य पीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्त सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभदिव्याम्बरैर्भासमानां पणत्किङ्किणी मेखला शोभमानां लसद्देवपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानाम्। पुलिन्देशकन्याघना भोगतुङ्ग स्तरालिङ्गनासक्तकाश्मीररागं नमस्याम्यहं तारकारेतहोर स्वभक्तावने सर्वदा सानुरागम्। विधौ क्लुप्तदण्डान् स्वलीलधृदाण्डान् निरस्ते भशुण्डान् विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदा षण्मृगाङ्गा
यदि स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबिम्ब कलङ्गैश्च हीना तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन् मन्दहासैः सहंसानि चञ्चत् कटाक्षावली भृङ्गसङ्घोज्ज्वलानि सुधास्यन्ति बिम्बाधराणि शसूनो तवालोकये षण्मुखाम्बोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु महीषत्कटाक्षः सकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुधाङ्गोद्भवो मेऽसि जीवेति षड्धा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारवृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिराम चलत्कुण्डलश्रीलसद्गण्डभाग कटौ पीतवासात्करे चारुशक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्य ह्वयत्यादराच्छङ्करे मातुरङ्गात् समुत्पत्य तातं श्रयन्तं कुमारं हराशिष्टगात्रं भजे बालमूर्तिम् कुमारेश सूनो गुहस्कन्दसेन पदे शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजा कान्तभक्तार्तिकारि प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कपोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपार्धगच्छिन्ति बिन्दीति मां तर्जयत्सु मयूरं समारुह्य माभीरिति त्वं पुरः शक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेन् एकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकः सिंहवक्त्रश्च दैत्य ममान्तर्हृदिस्थं मनक्लेशमेकं न हंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लृप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयाश प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्त पिशाचाश्च सर्वे
भवत्पत्रभूतिं विलोक्य क्षणातारकारे द्रवन्ति। दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिर्मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं भुवे सन्तु लीना ममाशेषभावाः। कलत्रं सुता बन्धुवर्गः पशुर्व नरो वाथ नारी गृहे ये मदीया यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार। मृगाः पक्षिणो दंशकाये च दुष्टा तथा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल। जनित्री पिता च स्वपुत्रापराधं सखेदेन किं देवसेनाधिनाथ अकञ्चादिबालो भवान् लोकतात क्षमस्वापराधं समस्तं महेश। नमः केकिने शक्तये चापि तुभ्यं नमच्छागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्द भूमन् जयावाररामन् जयामोघकीर्ति जयानन्द मूर्ते जयानन्द सिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिरानेश सूनो। भुजङ्गाख्यवृत्ते